అందరికీ నమస్సుమాంజలులు. స్తోత్ర కథనమునకు స్వాగతము. శ్రీ సుబ్రహ్మణ్య త్రిసతీ నామావళి. ఓం శ్రీం సౌం శరవణభవాయ నమః. ఓం శరత్చంద్రాయుతప్రభాయ నమః. ఓం శశాంకశేఖరసుతాయ నమః. ఓం సచీమాంగళ్యరక్షకాయ నమః. ఓం శతాయుష్యప్రదాత్రే నమః. ఓం శతకోటిరవిప్రభాయ నమః. ఓం శచీవల్లభసుప్రీతాయ నమః. ఓం శచీనాయకపూజితాయ నమః. ఓం సచీనాదచతుర్వక్త్రదేవదైత్యాభివందితాయ నమః. ఓం సచీసార్తిహరాయ నమః. ఓం శంభవే నమః. ఓం శంభూపదేశకాయ నమః. ఓం శంకరాయ నమః. ఓం శంకరప్రీతాయ నమః. ఓం సంజ్ఞాకకుసుమప్రియాయ నమః. ఓం శంకుకర్ణమహాకర్ణప్రముఖాది అభివందితాయ నమః. ఓం సచీనాదసుతాప్రాణనాయకాయ నమః. ఓం శక్తిపాణిమతే నమః. ఓం శంఖపాణిప్రియాయ నమః. ఓం శంకోపమషడ్గలసుప్రభాయ నమః. ఓం శంఖఘోషప్రియాయ నమః. ఓం శంఖచక్రశూలాదిక ఆయుధాయ నమః. ఓం శంఖధార అభిషేకాదిప్రియాయ నమః. ఓం శంకరవల్లభాయ నమః. ఓం శబ్దబ్రహ్మమయాయ నమః. ఓం శబ్దమూలాంతర ఆత్మకాయ నమః. ఓం శబ్దప్రియాయ నమః. ఓం శబ్దరూపాయ నమః. ఓం శబ్ద ఆనందాయ నమః. ఓం సచీస్తుతాయ నమః. ఓం శతకోటిప్రవిస్తారయోజనాయుతమందిరాయ నమః. ఓం శతకోటిరవిప్రఖ్యరత్నసింహాసన అన్వితాయ నమః. ఓం శతకోటిమహర్షీంద్రసేవితో భయపార్శ్వభువే నమః. ఓం శతకోటిసురస్త్రీణాం నృత్యసంగీతకౌతుకాయ నమః. ఓం శతకోటి ఇంద్రదిక్పాలహస్తచామరసేవితాయ నమః. ఓం శతకోటి అఖిలాండాదిమహాబ్రహ్మాండనాయకాయ నమః. ఓం శంఖపాణివిధిభ్యాం చ పార్శ్వయోర్ ఉపసేవితాయ నమః. ఓం శంఖపద్మనిధీనాం చ కోటిభిः పరిసేవితాయ నమః. ఓం శశాంక ఆదిత్యకోటిభిः సవ్యదక్షిణసేవితాయ నమః. ఓం శంఖపాలాధ్యష్ట నాగకోటిభిः పరిసేవితాయ నమః. ఓం సంసాకారపతాంగాదిగ్రహనక్షత్రసేవితాయ నమః. ఓం శశిభాస్కరభౌమాదిగ్రహదోష అర్తిభంజనాయ నమః. ఓం శతపత్రద్వయకరాయ నమః. ఓం శతపత్ర అర్చనప్రియాయ నమః. ఓం శతపత్ర సమాసీనాయ నమః. ఓం శతపత్ర ఆసనస్తుతాయ నమః. ఓం శరీర బ్రహ్మమూలాది షడాధార నివాసకాయ నమః. ఓం శతపత్ర సముత్పన్న బ్రహ్మగర్వ విభేదనాయ నమః. ఓం శశాంకాబ్ద జటాజూటాయ నమః. ఓం శరణాగతవత్సలాయ నమః. ఓం రకారరూపాయ నమః. ఓం రమణాయ నమః. ఓం రాజీవాక్షాయ నమః. ఓం రహోగతాయ నమః. ఓం రతీసకోటిసౌందర్యాయ నమః. ఓం రవికోటి ఉదయప్రభాయ నమః. ఓం రాగస్వరూపాయ నమః. ఓం రాగజ్ఞాయ నమః. ఓం రక్తాబ్జప్రియాయ నమః. ఓం రాజరాజేశ్వరీ పుత్రాయ నమః. ఓం రాజేంద్రవిభవప్రదాయ నమః. ఓం రత్నప్రభాకిరీటాగ్రాయ నమః. ఓం రవిచంద్రాగ్నిలోచనాయ నమః. ఓం రత్నాంగదమహాబాహవే నమః. ఓం రత్నతాటంకభూషణాయ నమః. ఓం రత్నకేయూరభూషాఢ్యాయ నమః. ఓం రత్నహారవిరాజితాయ నమః. ఓం రత్నకింకిణికాంచ్యాదిబుద్ధసత్కటిశోభితాయ నమః. ఓం రవసంయుక్తరత్నాభనూపురాంఘ్రిసరోరుహాయ నమః. ॐ रत्नकङ्कणचूल्यादिसर्वाभरणभूषिताय नमः। ॐ रत्नसिंहासनासीनाय नमः। ॐ रत्नशोभितमन्दिराय नमः। ॐ राकेन्दुमुखषट्काय नमः। ॐ रमावाण्यादिपूजिताय नमः। ॐ राक्षसामरगन्धर्वकोटिकोट्यभिवन्दिताय नमः। ॐ रणरङ्गे महादैत्यसङ्ग्रामजयकौतुकाय नमः। ॐ राक्षसानीकसंहारगोपाविष्टायुधान्विताय नमः। ॐ राक्षसाङ्गसमुत्पन्नरक्तपानप्रियायुधाय नमः। ॐ रवयुक्तधनुर्हस्ताय नमः। ॐ रत्नकुक्कुटधारणाय नमः। ॐ रणरङ्गजयाय नमः। ॐ रामास्तोत्रश्रवणकौतुकाय नमः। ॐ रम्भा घृताची विश्वाची मेनकादि अभिवन्दिताय नमः। ॐ रक्तपीताम्बरधराय नमः। ॐ रक्तगन्धानुलेपनाय नमः। ॐ रक्तद्वादशपद्माक्षाय नमः। ॐ रक्तमाल्यविभूषिताय नमः। ॐ रविप्रियाय नमः। ॐ रावणेशस्तोत्र साममनोहराय नमः। ॐ राज्यप्रदाय नमः। ॐ रन्ध्रगृहाय नमः। ॐ रतिवल्लभसुप्रियाय नमः। ॐ ऋणानुबन्धनिर्मुक्ताय नमः। ॐ राक्षसानेकनाशकाय नमः। ॐ राजीवसम्भवद्वेषिणे नमः। ॐ राजीवासनपूजिताय नमः। ॐ रमणीयमहाचित्रमयूरारूढसुन्दराय नमः। ॐ रमानादस्तुताय नमः। ॐ रामाय नमः। ॐ रकार आकर्षणक्रियाय नमः। ॐ वकाररूपाय नमः। ॐ वरदाय नमः। ॐ वज्रशक्ति अभयान्विताय नमः। ॐ वामदेवादिसम्पूज्याय नमः। ॐ वज्रपाणिमनोहराय नमः। ॐ वाणीस्तुताय नमः। ॐ वासवेशाय नमः। ॐ वल्लीकल्याणसुन्दराय नमः। ॐ वल्लीवदनपद्मार्काय नमः। ॐ वल्लीनेत्र उत्पलोडुपाय नमः। ॐ वल्लीद्विनयानन्दाय नमः। ॐ वल्लीचित्ततटामृताय नमः। ॐ वल्लीकल्पलतावृक्षाय नमः। ॐ वल्लीप्रियमनोहराय नमः। ॐ वल्लीकुमुदहास्येन्दवे नमः। ॐ वल्लीभाषितसुप्रियाय नमः। ॐ वल्लीमनोहृत्सौन्दर्याय नमः। ॐ वल्लीविद्युल्लताघनाय नमः। ॐ वल्लीमङ्गलवेषाढ्याय नमः। ॐ वल्लीमुखवशङ्कराय नमः। ॐ वल्लीकुचगिरिद्वन्द्वकुङ्कुमाङ्कितवक्षकाय नमः। ॐ वल्लीसाय नमः। ॐ वल्लभाय नमः। ॐ वायुसारथये नमः। ॐ वरुणस्तुताय नमः। ॐ वक्रतुण्ड अनुजाय नमः। ॐ वत्साय नमः। ॐ वत्सलाय नमः। ॐ वत्सरक्षकाय नमः। ॐ वत्सप्रियाय नमः। ॐ वत्सनाथाय नमः। ॐ वत्सवीरगणावृताय नमः। ॐ वारणाननदैत्यज्ञाय नमः। ॐ वाताविघ्नोपदेशकाय नमः। ॐ वर्णगात्रमयूरस्थाय नमः। ॐ वर्णरूपाय नमः। ॐ वरप्रभवे नमः। ॐ वर्णस्थाय नमः। ॐ वारणारूढाय नमः। ॐ वज्रशक्ति आयुधप्रियाय नमः। ॐ वामाङ्गाय नमः। ॐ वामनयनाय नमः। ॐ वचद्भुवे नमः। ॐ वामनप्रियाय नमः। ॐ वरवेषधराय नमः। ॐ वामाय नमः। ॐ वाचस्पतिसमर्चिताय नमः। ॐ वसिष्ठादिमुनिश्रेष्ठवन्दिताय नमः। ॐ वन्दनप्रियाय नमः। ॐ वकारनृपदेवस्त्रीचोरभूतादिमोहनाय नमः। ॐ नकाररूपाय नमः। ॐ नादान्ताय नमः। ॐ नारदादिमुनिस्तुताय नमः। ॐ नकारपीठमध्यस्थाय नमः। ॐ नगभेदिने नमः। ॐ नगेश्वराय नमः। ॐ नकारनादसन्तुष्टाय नमः। ॐ नागासनरथस्थिताय नमः। ॐ नकारजपसुप्रीताय नमः। ॐ नानावेषाय नमः। ॐ नगप्रियाय नमः। ॐ नकारबिन्दुनिलयाय नमः। ॐ नवग्रहस्वरूपकाय नमः। ॐ नकारपठनानन्दाय नमः। ॐ नन्दिकेश्वरवन्दिताय नमः। ॐ नकारघण्टानिनदाय नमः। ॐ नारायणमनोहराय नमः। ॐ नकारनादश्रवणाय नमः। ॐ ननिलोद्भवशिक्षकाय नमः। ॐ नकारपङ्कज आदित्याय नमः। ॐ नववीरादिनायकाय नमः। ॐ नकारपुष्पभ्रमराय नमः। ॐ नवरत्नविभूषणाय नमः। ॐ नकार अनर्घशयनाय नमः। ॐ नवशक्तिसमावृताय नमः। ॐ नकारवृक्षकुसुमाय नमः। ॐ नाट्यसङ्गीतसुप्रियाय नमः। ॐ नकारबिन्दुनादघ्नाय नमः। ॐ नयज्ञाय नमः। ॐ नयनोद्भवाय नमः। ॐ नकारपर्वतेन्द्र अग्रसमुत्पन्नसुधारणये नमः। ॐ नकारपेटकमणये नमः। ॐ नादपर्वतमन्दिराय नमः। ॐ नकारकरुणानन्दाय नमः। ॐ नादात्मने नमः। ॐ नागभूषणाय नमः। ॐ नकारकिङ्किणीभूषाय नमः। ॐ नयनादृश्यदर्शनाय नमः। ॐ नकारवृषभावासाय नमः। ॐ नामपारायणप्रियाय नमः। ॐ नकारकमलारूढाय नमः। ॐ नामानन्तसमन्विताय नमः। ॐ नकारतुरगारूढाय नमः। ॐ नवरत्नादिदायकाय नमः। ॐ नकारमकुटज्वालामणये नमः। ॐ नवनिधिप्रदाय नमः। ॐ नकारमूलमन्त्रार्थाय नमः। ॐ नवसिद्धादिपूजिताय नमः। ॐ नकारमूलानादान्ताय नमः। ॐ नकारस्तम्भनक्रियाय नमः। ॐ भकाररूपाय नमः। ॐ भक्ताब्धाय नमः। ॐ भवाय नमः। ॐ भर्गाय नमः। ॐ भयापहाराय नमः। ॐ भक्तप्रियाय नमः। ॐ भक्तवन्द्याय नमः। ॐ भगवते नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्तार्तिभञ्जनाय नमः। ॐ भद्राय नमः। ॐ भक्तसौभाग्यदायकाय नमः। ॐ भक्तमङ्गलदात्रे नमः। ॐ भक्तकल्याणदर्शनाय नमः। ॐ भक्तदर्शनसन्तुष्टाय नमः। ॐ भक्तसङ्घसुपूजिताय नमः। ॐ भक्तस्तोत्रप्रियानन्दाय नमः। ॐ भक्ताभीष्टप्रदायकाय नमः। ॐ भक्तसम्पूर्णफलदाय नमः। ॐ भक्तसाम्राज्यभोगदाय नमः। ॐ भक्तसालोक्यसामीप्यरूपमोक्षवरप्रदाय नमः। ॐ भवौषधये नमः। ॐ भवज्ञाय नमः। ॐ भवारण्यदवानलाय नमः। ॐ भवान्धकारमार्ताण्डाय नमः। ॐ भववैद्याय नमः। ॐ भवायुधाय नमः। ॐ भवशैलमहावज्राय नमः। ॐ भवसागरनाविकाय नमः। ॐ भवमृत्युभयध्वंसिने नमः। ॐ भावनातीतविग्रहाय नमः। ॐ भयभूतपिशाचघ्नाय नमः। ॐ भास्वराय नमः। ॐ भारतीप्रियाय नमः। ॐ भाषितध्वनिमूलान्ताय नमः। ॐ भावाभावविवर्जिताय नमः। ॐ भानुकोपपितृध्वंसिने नमः। ॐ भारतीसोपदेशकाय नमः। ॐ भार्गवीनायकश्रीमद्भागिनेयाय नमः। ॐ भवोद्भवाय नमः। ॐ भारक्रौञ्चासुरद्वेषाय नमः। ॐ भार्गवीनाथवल्लभाय नमः। ॐ भारक्रौञ्चासुरद्वेषाय नमः। ॐ भार्गवीनाथवल्लभाय नमः। ॐ भटवीरनमस्कृत्याय नमः। ॐ भटवीरसमावृताय नमः। ॐ भटतारागणोद्वीसाय नमः। ॐ भटवीरगणस्तुताय नमः। ॐ भागीरथेयाय नमः। ॐ भाषार्थाय नमः। ॐ भावनासबरीप्रियाय नमः। ॐ भकारे कलिचोरारिभूतादि उच्चाटनोद्यताय नमः। ॐ वकारसुकला संस्थाय नमः। ॐ वरिष्ठाय नमः। ॐ वसुदायकाय नमः। ॐ वकारकुमुदेन्दवे नमः। ॐ वकाराब्धिसुधामयाय नमः। ॐ वकारामृतमाधुर्याय नमः। ॐ वकारामृतदायकाय नमः। ॐ दक्षे वज्राभीतियुताय नमः। ॐ वामे शक्तिवरान्विताय नमः। ॐ वकारोदधिपूर्णेन्दवे नमः। ॐ वकारोदधिमौक्तिकाय नमः। ॐ वकारमेघसलिलाय नमः। ॐ वासवात्मजरक्षकाय नमः। ॐ वकारफलसारज्ञाय नमः। ॐ वकारकलसामृताय नमः। ॐ वकारपङ्कजरसाय नमः। ॐ वीसवे नमः। ॐ वंशविवर्धनाय नमः। ॐ वकारदिव्यकमलभ्रमराय नमः। ॐ वायुवन्दिताय नमः। ॐ वकारशशिसाङ्कासाय नमः। ॐ वज्रपाणिसुताप्रियाय नमः। ॐ वकारपुष्पसद्गन्धाय नमः। ॐ वकारतटपङ्कजाय नमः। ॐ वकारभ्रमरध्वानाय नमः। ॐ वयस्तेजोबलप्रदाय नमः। ॐ वकारवनितानाथाय नमः। ॐ वस्याद्यष्टक्रियाप्रदाय नमः। ॐ वकारफलसत्काराय नमः। ॐ वकाराज्यहुतासनाय नमः। ॐ वर्चस्विने नमः। ॐ वाग्मनोतीताय नमः। ॐ वात्यापरिकृतप्रियाय नमः। ॐ वकारवटमूलस्थाय नमः। ॐ वकारजलधेस्तटाय नमः। ॐ वकारगङ्गावेगाब्धये नमः। ॐ वज्रमाणिक्यभूषणाय नमः। ॐ वातरोगहराय नमः। ॐ वाणीगीतश्रवणकौतुकाय नमः। ॐ वकारमकरारूढाय नमः। ॐ वकारजलदेः पतये नमः। ॐ वकारामलमन्त्रार्थाय नमः। ॐ वकारगृहमङ्गलाय नमः। ॐ वकारस्वर्गमहेन्द्राय नमः। ॐ वकारारण्यवारणाय नमः। ॐ वकारपञ्जरसुखाय नमः। ॐ बलारितनयास्तुताय नमः। ॐ वकारमन्त्रमलयसानुमन्मन्दमारुताय नमः। ॐ वाद्यन्तभान्तषट्क्रमञ्चपान्ते शत्रुभञ्जनाय नमः। ॐ वज्रहस्तसुतावल्ली वामदक्षिणसेविताय नमः। ॐ वकुलोत्पलकादम्बपुष्पदामस्वलङ्कृताय नमः। ॐ वज्रशक्यादिसम्पन्न द्विषट्पाणिसरोरुहाय नमः। ॐ वासनागन्धलिप्ताङ्गाय नमः। ॐ वषट्काराय नमः। ॐ वसीकराय नमः। ॐ वासनायुक्तताम्बूलपूरिताननसुन्दराय नमः। ॐ वल्लभानाथसुप्रीताय नमः। ॐ वरपूर्ण अमृतोदधये नमः। इति श्रीसुब्रह्मण्यत्रिशती नामावलिः। सर्वे जनाः सुखिनो भवन्तु। शुभं भवतु।